ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रथितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवता। ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रथितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवता। ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रथितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवता।